पञ्चदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखामश्वत्थं प्राहुर्व्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदविता अधश्चोर्ध्वं प्रसिता तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलानि नुसन्ततानि कर्मानुबन्धेन मनुष्यलोके नरोपमस्येह ततोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलमसङ्गसत् न दृढेन चेत्त्वा ततः पदं तत्परिमार्गितो यस्मिन् गता न निवर्तन्ते भूयः तमेव चाद्यं पुरुषं प्रवद्य यतः प्रवेद्य प्रसुता पुराणे निर्माणमोहाजितसङ्गदोषा अध्यात्मनत्याविनित्यकामाः तन्मे विमुक्ता सुखदोषसङ्गे गच्छन्तमूढा पदमो वयं ततः न तद्भासयते सूर्यो न शशाको न पावक यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांसो देवलोके देवभूतः सनातनः मनसष्टानीन्द्रियाणि प्रकृतिसा निकर्षते शरीरय्यदवाप्नोति यच्छापत्क्रामते सरः गृहेतैतानि संयाते वायुर्गन्धानि वार्तया श्रोत्रं चक्षुर्स्पर्शनं च रसरङ्घ्राणमेव च अधिष्ठानमिन्द्रियाणि विषयाणि वसेवते उत्क्रामन्तं स्थितं भावे भुञ्जानं वा गुणान्वितं विमूढानानि पश्यन्ते ज्ञानचक्षुषा यतन्तो योगिनश्चैन्यं पश्यन्त्यात्मन्यवस्थितं यतन्तो योगिनश्चैन्यं पश्यन्त्यात्मन्यवस्थितं यतन्तो कृतात्मानो नैनं पश्यन्तस्तेजसा यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्यमामकं गामाभिश्च च भूतानि धारयाम्यहमोजसा वसनामि च सदे सर्वा सोमो त्वारसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमयुक्तः प्रजामन्यं चतुर्विधं सर्वस्य चाहं हृदसन्निविष्टो अतः स्मृते ज्ञानमोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहं द्वाविमूरुषो लोके क्षरक्षाक्षर एव च षडक्षराणि भूतानि षोडशोच्चरोच्यते अष्टमप्रशस्तन्यः परमात्मा त्रिधारितः यो लोकत्रयमावेश्य विवर्तो वयेश्वरः यस्माक्षरमचेतोऽहमक्षराय पितोत्तमः अतोऽस्मि लोके वेदे च कथितः पुरुषोत्तमः यो मामेवं सम्मूढो जानाति पुरुषोत्तमं स सर्ववेद् मां सर्वभावेन भारत यतो विहतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमासा कृतकृतश्च भारत ॐ तस्य तथे श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम 15